प्रार्थना लि पैल वसुदे वसुतन्देवङ्कंसचाडूरमर्दनं देवकी परमानन्दौ कृष्णौ वन्दे जगद्गुरुं श्रीकृष्णौ वन्दे जगद्गुरुं जय श्रीकृष्ण ॐ श्री ओम परमात्मने नमः श्री मद भगवद गीता अथ नवम अध्यायः श्री भगवानुवाच इदन्त तु ते गुह्यतमं प्रवक्ष्यामेन सूर्यवे ज्ञानं विज्ञान सहितं यज्ञात्वा मोक्षसे सुभाः राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगमन्धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धदानाः पुरुषाद्धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततमिदं सर्ववन् जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमहीश्वरम् भूतभृन्न भूतस्थो ममात्मा भूतभावनः यथा काशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्ते यप्रकृति यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टव्यविसृजामि पुनः पुनः भूतग्राममं कृष्ण अवशं प्रकृतेर्वसात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तन्तेषु कर्मसु मयाध्यक्षेण प्रकृतिः श्रूयते सचराचरम् हेतुनानेन कान्ते यजगद्विपरिवर्तते अवजानन्ति मा मूढा मानुषी तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम् मोघाशामोघकर्माणो मोगा मोघज्ञानाविचेतसः राक्षसीमासुरी चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थदैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततङ्कीर्तयन्तो मा यतन्तश्च दृढव्रताः नमस्यन्तश्च माम् भक्त्या नित्ययुक्ता उपासते

मन्त्रोऽहमहमेवाज्यमहमग्निरहं हुतम् पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोऽङ्काररिक्षामयजुरेव च गतिर्भर्ता प्रभुःसाक्षी शरणं सुहृत् प्रवः प्रलयस्थानं निधानं बीजमौव्ययम् वर्षन् वर्षन्निगृह्णाम्युत्सृजामि च अमृतैश्चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्यमां सोमपापूतपापाय जैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकमसनन्ति दिव्यां दिवि देवभोगान् तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुणे मर्त्यलोकं विशन्ति एवन्त्रयीधर्ममनुप्रपन्नागतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मा ये जना पर्युपासते तेषान् नित्याभियुक्ता न योगक्षेमौ वहाम्यहम् येऽप्यन्यदेवता भक्त्या यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्ते विधिपूर्वकम् अहम् हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेन वन्ति ते यान्ति देवव्रता देवान्पित्रे यान्ति पितेव्रताः भूतानि यान्ति भूते या यान्ति मद्याजिनोऽपि माम् पत्रम् पुष्पम् फलन्तो यञ यो मे भक्त्या प्रयच्छति तदहं भक्त्युप्रहृतमस्नामि प्रयतात्मनः यत्करोषि यदस्नासि यज्जुहोषि यत यत्तपस्य यत कौन्तेयत्तत्पुरुषवमदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु माम् भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग व्यवसितो हि सः क्षिप्रम् भवति धर्मात्मा अस्वच्छान्ति निगच्छति कौन्ते यप्रतिजानी हि न मे भक्त प्रणश्यति हि पार्थव्यपाश्रित्य येऽपि स्युपापयो नयः स्त्रियो वैश्यास्तथा सूत्रास्ते पियांति पराङ्गतिम् किं पुनर्ब्रह्मणा पुण्या भक्ता राजर्षयस्तथा इमं प्राप्य भजस्व माम् मन्मनाभव मद्याजी नमस्कुर मे वैश्यसी युक्त वम आत्मा मत्परायण तत्सदी श्रीमद्भगवद्गीतासु उपनिषत्सुब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्याराजगुह्ययोगो नाम नमोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु हरये नमः योगेशं सचिदानन्दौ। वासुदेवं ब्रजप्रियं धर्मसंस्थापकं वीरं कृष्णौ वन्दे जगद्गुरुं श्री वन्दे जगद्गुरुं जय श्री कृष्ण सोस्वर वाचनको क्रममा केही नबाट भूल भए क्षमा प्राप्त दिछु धन्यवाद हरि